ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ ఏలూరు జిల్లాలో పర్యటిస్తున్నారు. ద్వారకా తిరుమల మండలం ఐఎస్ జగన్నాథపురంకు చేరుకున్నారు. శ్రీ లక్ష్మీ నరసింహస్వామి ఆలయంలో ప్రత్యేక పూజలు చేస్తున్నారు. ఇప్పుడు ఆ కార్యక్రమం లైవ్లో చూద్దాం. అన్న నాది వస్తుందా స్వామి? వస్తుందా? ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ ఏలూరు జిల్లాలో పర్యటిస్తున్నారు. ద్వారకా తిరుమల మండలం ఐఎస్ జగన్నాథపురంకు చేరుకున్నారు. శ్రీ లక్ష్మీ నరసింహస్వామి ఆలయంలో ప్రత్యేక పూజలు చేస్తున్నారు. ఒక స్టాండ్ వేసాడు. अस्मिन् वर्तमानस्य महार्गजान्द्रमानेन श्री विश्वावसनाम संवत्सरे दक्षिणायने हिमवन्तऋतौ मार्गशिरमासे शुक्लपक्षे चतुर्भ्याम् इन्दुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुण विशेषणविशिष्टायाम् शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य श्रियःपतेः काश्यपदगोत्रोद्भवस्य
శ్రీ కనకవల్లి సహిత లక్ష్మీ నృసింహస్వామినః దేవతా ప్రీత్యర్థో అస్య యజమానస్య జనకుల గోత్రోద్భవస్య ఉత్తరాషాఢ నక్షత్ర జాతస్య మకరరాశే జాతస్య పవన్ కళ్యాణ్ నామధేయస్య ధర్మపత్ని సమేతస్య సహ కుటుంబస్య బాంధవస్య క్షేమస్థైర్యధైర్య విద్యాభయాజరారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థో सर्वेषां भक्तजनानां क्षेमस्थैर्यधैर्य विजयाभयाजरारोग्य ऐश्वर्याभिवृद्ध्यर्थो श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिनः देवता प्रीत्यर्थो सम्भवद्भिर्द्रव्यैः सम्भवद्भिर्पचारैः सम्भाविता नियमेन यथाशक्ति पुष्पार्चनं करिष्ये। ध्यानम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नृसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् वज्रनखाय विद्महे देशदृष्टाय धीमहि तन्नो नरसिंह प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामी देवताभ्यो नमः। ध्यानम् समर्पयामि। सहस्रवीरुडा पुरुषः सहस्राक्ष सहस्रपाद सभूमिम् विश्वतो वृत्वा अत्यतिष्ठत्दशाङ्गुलम् आवाहनम् समर्पयामि। पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उदामृतत्वस्येषाणः यदन्नेनातिरोहति आसनम् समर्पयामि। एतावानस्य महिमा अदोच्चायागुश्च पूरुषः विश्वाभूतानि त्रिपादस्यामृतम् दिवि पादयोः पाद्यम् समर्पयामि। त्रिपादोर्भवते पुरुषः पादो स्नेहा भवात् पुनः ततो विश्वम् जक्रामतु शासनानशने अभि तत्तयोः अर्घ्यम् समर्पयामि। तस्मात् विराटजायत विराजोऽधिपूरुषः स जातोऽत्यरिक्षत पश्चाद्भो विमथो परः मुखे आचमनीयम् समर्पयामि। यत्पुरुषेण हविषा देवा यज्ञवसन्मता वसन्तोऽस्यासीराज्यम् ग्रीष्मयध्मः शरद्धभिः शुद्धोदकस्नानम् समर्पयामि। सप्ताक्षरसन्परिधयः सप्तसमिधः कृताः देवा यज्ञम् तन्मानाः अवघ्नन् पुरुषम् पशुम्। श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामी देवताभ्यो नमः। वस्त्रम् समर्पयामि। संयज्ञम् बर्हिः प्रोक्षन् पुरुषम् जातमकृतः येन देवा इदन्त साध्यार्षयश्चये उपवेदम् समर्पयामि। तस्मात् यज्ञात् सर्वभूतः सम्भृतम् मृगराज्यम् पशुगुस्ताविश्चक्रेवायव्यानो आरण्यान् ग्राम्याश्रये द्वितीयश्री चन्दनम् समर्पयामि। ओम् केशवाय नमः। ओम् नारायणाय नमः। ओम् माधवाय नमः। ओम् गोविन्दाय नमः। ओम् विष्णवे नमः। ओम् मधुसूदनाय नमः। ओम् त्रिविक्रमाय नमः। वामनाय नमः। ओम् श्रीधराय नमः। ओम् ऋषिकेशाय नमः। ओम् पद्मनाभाय नमः। ओम् दामोदराय नमः। ओम् सङ्कर्षणाय नमः। ओम् वासुदेवाय नमः। ओम् प्रद्युम्नाय नमः। ओम् अनिरुद्धाय नमः। ओम् पुरुषोत्तमाय नमः। ओम् मदोक्षयाय नमः। ओम् नारसिंहाय नमः। ओम् अच्युताय नमः। ओम् जनार्दनाय नमः। ओम् उपेन्द्राय नमः। ओम् हरये नमः। ओम् श्रीकृष्णाय नमः। ओम् श्रीकृष्णवरब्रह्मणे नमः। भवाय देवाय नमः। ओम् सर्वाय देवाय नमः। ओम् ईशानाय देवाय नमः। ओम् पशुपतये देवाय नमः। ओम् रुद्राय देवाय नमः। ओम् उग्राय देवाय नमः। ओम् भीमाय देवाय नमः। ओम् महतो देवाय नमः। ओम् कनकवल्ली सहित लक्ष्मी नृसिंहस्वामी देवताभ्यो नमः। नानाविधपरिमलपत्रपुष्पाक्षरपूजाम् समर्पयामि। यत्पुरुषम् जमदुः कल्पयन् भण्डस्य कौ बाहु काभोरोपादार्च्यते धूपमाघ्रापयामि। ब्राह्मणोऽस्य मुखमाचयेत् बाहुराजन्यः कृतः पूर्वोदरश्चैत्रैष्यः अध्यागुम् शूद्रो जायत प्रत्यक्षदेवं दर्शयामि। धूपदीपानन्तरम् शुद्ध आचमनीयम् समर्पयामि।